अथ चतुर्थोऽध्यायः। श्रीशुक उवाच नाभागो न भगापत्यं यं ततं भ्रातरः कविं यविष्ठं व्यभजन्दायं ब्रह्मचारिणमागतं भ्रातरो भङ्क्त किं मह्यं भजाम पितरं तव त्वां ममार्यास्तता भङ्क्षुर्मा पुत्रकतदादृथाः इमे अङ्गिरसः सत्रमासतेद्य सुमेधसः षष्ठमुपेत्याह कवे मुह्यन्ति कर्मणि तांस्त्वं संशयसूक्ते द्वे वैश्वदेवे महात्मनः ते स्वर्यन्तो धनं सत्र परिशेषितमात्मनः दास्यन्ति तेऽथ तान् गच्छ तथा स कृतवान् यथा तस्मै दत्त्वा ययुस्वर्गं ते सत्र परिशेषितं तं कश्चित् स्वीकरिष्यन्तं पुरुषः कृष्णदर्शनः उवाचोत्तरतोऽभ्येत्य ममेदं वास्तुकं वसु ममेदमृषिभिर्दत्तमिति तर्हि स्म मानवः स्यान्नौ ते पितरिप्रश्नः पृष्टवान् पितरं तथा यज्ञवास्तुगतं सर्वमुच्छिष्टं ऋषयः क्वचित् चक्रुर्विभागं रुद्राय सदेवः सर्वमर्हति नाभागस्तं प्रणम्याह तवेश किल वास्तुकम् इत्याह मे पिता ब्रह्मन् शिरसा त्वां प्रसादये यत्ते पिता वदद्धर्मं त्वं च सत्यं प्रभाषसे ददामि ते मन्त्रदृशे ज्ञानं ब्रह्म सनातनं गृहाण द्रविणं दत्तं मत्सत्रे परिशेषितम् इत्युक्त्वान्तर्हितो रुद्रो भगवान् सत्यवत्सलः य एतत् संस्मरेत् प्रातः सायं च सुसमाहितः कविर्भवति मन्त्रज्ञो गतिं चैव तथात्मनः नाभागादम्बरीशो भून्महाभागवतः कृति नास्पृशद्ब्रह्मशापोऽपि यं न प्रतिहतः क्वचित् राजोवाच भगवन् श्रोतुमिच्छामि राजर्षेस्तस्य धीमतः न प्राभुद्यत्र निर्मुक्तो ब्रह्मदण्डो दुरत्ययः। श्रीशुक उवाच अम्बरीशो महाभागः सप्तद्वीपवतीं महीम् अव्ययां च श्रियं लब्ध्वा विभवं चातुलं भुवि मेनेति दुर्लभं पुंसां सर्वं तत्स्वप्नसंस्तुतं विद्वान् विभवनिर्वाणं तमो विशति यत्पुमान् वासुदेवे भगवति तद्भक्तेषु च साधुषु प्राप्तो भावं परं विश्वं येनेदं लोष्टवत् स्मृतं स वै मनः कृष्णपदारविन्दयोर्वचांसि वैकुण्ठगुणानुवर्णने करौ हरेर्मन्दिरमार्जनादिषु श्रुतिं चकाराच्युत सत्कथोदये मुकुन्दलिङ्गालयदर्शने दृशौ तद्भृत्य गात्रस्पर्शेऽङ्गसङ्गमं घ्राणं च तत्पादसरोजसौरभे श्रीमत्तुलस्यारसनां तदर्पिते पादौ हरेः क्षेत्रपदानुसर्पणे शिरो हृषीकेशपदाभिवन्दने कामं च दास्येन तु कामकाम्यया यथोत्तमश्लोकजनाश्रया रतिः एवं सदा कर्मकलापमात्मनः परेधि यज्ञे भगवत्यधोक्षजे सर्वात्मभावं विदधन् महीमिमां तन्निष्ठविप्राभिहितः शशासः ईजेष्वमेधैरधियज्ञमीश्वरं महाविभूत्योपचिताङ्गदक्षिणैः ततैर्वसिष्ठासितगौतमादिभिर्धन्वन्यभिस्रोतमसौ सरस्वतीं यस्य क्रतुषु गीर्वाणैः सदस्या ऋत्विजो जनाः तुल्यरूपाश्चानिमिषा व्यदृश्यन्त सुवाससः स्वर्गो न प्रार्थितो यस्य मनुजैरमरप्रियः शृण्वद्भिरुपगायद्भिरुत्तमश्लोकचेष्टितं समर्थयन्ति तान् कामाः स्वाराज्यपरिभाविताः दुर्लभानापि सिद्धानां मुकुन्दं हृदि पश्यतः स इत्थं भक्तियोगेन तपोयुक्तेन पार्थिवः स्वधर्मेण हरिं प्रीणन् संगान् सर्वाञ्छनैर्जहौ गृहेषु दारेषु सुतेषु बन्धुषु द्वीपोत्तमस्यन्दनवाजिपत्तिषु अक्षय्यरत्नाभरणायुधादीष्वनन्तकोशेष्वकरोदसन्मतिम् तस्माददाद्धरिश्चक्रं प्रत्यनीकभयावहम् एकान्तभक्तिभावेन प्रीतो भृत्याभिरक्षणम् आरिराधैषुः कृष्णं महिष्यातुल्यशीलया युक्तः संवत्सरं वीरो दधार द्वादशी व्रतं व्रतान्ते कार्तिके मासे त्रिरात्रं समुपोषितः स्नातः कदाचित् कालिन्द्यां हरिं मधुवनेर्चयत् महाभिषेकविधिना
तद्गतान्तरभावेन पूजयामास केशवं। ब्राह्मणांश्च महाभागान् सिद्धार्थानपि भक्तितः गवां रुक्मविषाणीनां रूप्याङ्घ्रीणां सुवाससां पयःशीलवयो रूपवत्सोपस्करसम्पदां प्राहिणोत्साधु विप्रेभ्यो गृहेषु न्यर्बुदानिषट् भोजयित्वा द्विजानगरे स्वाद्वन्नं गुणवत्तमं लब्धकामैरनुज्ञातः पारणायोपचक्रमे तस्य तर्ह्यतिथिः साक्षात् दुर्वासा भगवान् अभूत् तमानर्चातिथिं भूपः प्रत्युत्थानासनार्हणैः ययाचे व्यवहाराय पादमूलमुपागतः प्रतिनन्द्य स तद्याच्यां कर्तुमावश्यकं गतः निममज्ज बृहद्ध्यायन् कालिन्दी सलिले शुभे मुहूर्तार्धावशिष्टायां द्वादश्यां पारणं प्रति चिन्तयामास धर्मग्नो द्विजैस्तद्धर्मसङ्कटे ब्राह्मणातिक्रमे दोषो द्वादश्यां यदपारणे यत्कृत्वा साधु मे भूयादधर्मो वा न मां स्पृशेत् अम्भसा केवलेनाथ करिष्ये व्रतपारणं प्राहुरभक्षणं विप्राह्यशितं नाशितं च तत् इत्यपः प्राश्य राजर्षिश्चिन्तयन् मनसाच्युतं प्रत्यचष्ट कुरुश्रेष्ठ द्विजागमनमेव सः दुर्वासा यमुनाकूलात् कृतावश्यक आगतः राज्ञाभिनन्दितस्तस्य बुबुधे चेष्टितं धिया मन्युना प्रचलद्गात्रो भ्रुकुटीकुटिलाननः बुभुक्षितश्च सुतरां कृताञ्जलिमभाषत अहो अस्य नृशंसस्य श्रियोन्मत्तस्य पश्यत धर्मव्यतिक्रमं विष्णोर्भक्तस्येष मानिनः यो मामतिथिमायातमातिथ्येन निमन्त्र्य च अदत्त्वा भुक्तवांस्तस्य सद्यस्ते दर्शये फलम् एवं ब्रुवाण उत्कृत्य जटां रोषविदीपितः तया स निर्ममे तस्मै कृत्यां कालानलोपमां तामापततिं ज्वलतीमसि हस्तां पदा भुवं वेपयन्तीं समुद्वीक्ष्य न च चालपदान् नृपः प्राग्दिष्टं भृत्य रक्षायां पुरुषेण महात्मना ददाह कृत्यां तां चक्रं क्रुद्धा हेमिव पावकः तदभिद्रवदुद्वीक्ष्य स्वप्रयासं च निष्फलं दुर्वासा दुद्रुवे भीतो दिक्षु प्राणपरीप्सया तमन्वधावद् भगवद्रथाङ्गं दावाग्निरुद्धूतशिखो यथाहिं तथानुशक्तं मुनिरीक्षमाणो गुहां विविक्षु प्रससारमेरोः दिशो नभक्ष्मां विवरान् समुद्रान् लोकान् सपालांस्त्रिदिवं गतः सः यतो यतो धावति तत्र तत्र सुदर्शनं दुष्प्रसहं ददर्श अलब्धनाथः स यदा कुतश्चित् सन्त्रस्तचित्तो रणमेषमाणः देवं विरिञ्चं समगाद्विधातस्त्राह्यात्मयोने जिततेजसो मां ब्रह्मोवाच स्थानं मदीयं सह विश्वमेतत्क्रीडावसाने द्विपरार्धसंज्ञे भ्रूभङ्गमात्रेण हि सन्धिदक्षोः कालात्मनो यस्य तिरो भविष्यति अहं भवो दक्षभृगुप्रधानः प्रजेश भूतेश सुरेश मुख्याः सर्वे वयं यन्नियमं प्रपन्ना मूर्ध्न्यर्पितं लोकहितं वहामः प्रत्याख्यातो विरिञ्चेन विष्णुचक्रोपतापितः दुर्वासाः शरणं यातः शर्वं कैलासवासिनं श्रीरुद्र उवाच वयं न तात प्रभवाम भूम्नि यस्मिन् परेण्येऽप्यज जीवकोशाः भवन्ति काले न भवन्ति हि दृशाः सहस्रशो यत्र वयं भ्रमामः अहं सनत्कुमारश्च नारदो भगवानजः कपिलोपान्तरतमो देवलो धर्म आसुरिः मरीचि प्रमुखाश्चान्ये सिद्धेशाः पारदर्शनाः विदाम न वयं सर्वे यन्मायां मायया वृताः तस्य विश्वेश्वरस्येदं शस्त्रं दुर्विषहंहिनः तमेव शरणं याहि हरिस्तेषं विधास्यति ततो निराशो दुर्वासाः पदं भगवतो ययौ वैकुण्ठाख्यं यदध्यास्ते श्रीनिवासश्रिया सह सन्दह्यमानो जितशस्त्रवह्निना तत्पादमूले पतितः स वेपथुः आहाच्युतानन्तसदीप्सितप्रभो कृतागसम्मावहि विश्वभावन अजानता ते परमानुभावं कृतं मयाघं भवतः प्रियाणां विदेहि तस्यापचितिं विधातर्मुच्येत यन्नाम्न्युदितेनारकोऽपि श्रीभगवानुवाच अहं भक्तपराधीनो ह्यस्वतन्त्र इव द्विज साधुभिर्ग्रस्तहृदयो भक्तैर्भक्तजनप्रियः
नाहमात्मानमाशासे मद्भक्तैः साधुभिर्विना श्रियं चात्यन्ति किं ब्रह्मन् येषां गतिरहं परा। ये दारागारपुत्राप्तान् प्राणान् वित्तमिमं परं हित्वा मां शरणं याताः कथं तांस्त्यक्तुमुत्सहे। मयि निर्बद्धहृदयाः साधवः समदर्शनाः वशीकुर्वन्ति मां भक्त्या सत्स्त्रियः सत्पतिं यथा। मत्सेवया प्रतीतं च सालोक्यादिचतुष्टयं निच्छन्ति सेवया पूर्णाः कुतोऽन्यत्कालविद्रुतं। साधवो हृदयं मह्यं साधूनां हृदयं त्वहं मदन्यत्तेन जानन्ति नाहं तेभ्यो मनागपि। उपायं कथयिष्यामि तव विप्र शृणुष्व तत्। अयं ह्यात्माभिचारस्ते यतस्तं यातु वै भवान्। साधुषु प्रहितं तेजः प्रहर्तुः कुरुते शिवम्। तपोविद्या च विप्राणां निःश्रेयसकरे उभे त एव दुर्विनीतस्य कल्पेते कर्तुरन्यथा। ब्रह्मंस्तद्गच्छ भद्रं ते नाभागतनयं नृपं क्षमापय महाभागं ततः शान्तिर्भविष्यति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे अम्बरीषचरिते चतुर्थोऽध्यायः।